एकवृन्द षण्णवति कोटि अष्टालक्षाति पञ्चाशत्सहस्र पञ्चविंशत्युत्तरशततमे सृष्टिसंवत्सरे एकाशीत्युत्तराद्विसहस्रतमे पिङ्गलनाम्नि विक्रमसंवत्सरे उत्तरायणे शिरऋतौ माघमासे कृष्णपक्षे द्वितीयायां तिथौ बुधवासरे घोरादिसप्तलोकानां मन्यतमे घोरलोके जम्बूद्वीपे भरतखण्डे आर्यावर्तदेशान्तर्गते उत्तराखण्डप्रान्ते पावनगङ्गायाः पवित्रतीरे हरिद्वारमहातीर्थसमीपे स्थिते पतञ्जलियोगपीठस्थे योगग्रामस्य पवित्रयज्ञवेदिकायां वयं सर्वे उत्कर्षस्य जन्मदिवसोपलक्ष्ये विशिष्टं यज्ञं श्रद्धया भक्त्या शान्त्या धैर्येण च करिष्यामहे। हे प्रभो कार्यमिदं सफलं निर्विघ्नं सम्पन्नं भवेत्।